परमेश्वरः गुरु साक्षात् परब्रह्म तस्मै श्री गुरवे नमः। ओम श्री कृष्ण परब्रह्मणे नमः। श्रीमद्भगवद्गीता वार्ताय प्रतिकोटितां भगवता नारायणेन स्वयं व्यासेन प्रतिज्ञां पुराणमुनिना मध्ये महाभारतम् अद्वैतामृतवर्षिणीं भगवतीम् अष्टादशाध्यायिनीम् अम्ब त्वामनुसन्ततानि भगवद्गीते भगवद्वेषिणीम्। धर्मक्षेत्रे कुरुक्षेत्रे समवेतायुयुत्सवः मामकाः पाण्डवाश्चैव किमकुर्वत सञ्जय। कर्मण्येवाधिकारस्ते मा फलेषु कदाचन मा कर्मफलहेतुर्भुः मा ते सङ्गोऽस्त्वकर्मणि। कर्मेन्द्रियाणि संयम्य य आस्ते मनसा स्मरन् इन्द्रियार्थान् विमूढात्मा मिथ्याचारस्य उच्यते। यदा यदा हि धर्मस्य ग्लानिर्भवति भारत अभ्युत्थानमधर्मस्य तदात्मानं सृजाम्यहम्। परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्म संस्थापनार्थाय सम्भवामि युगे युगे। विद्या विनय संपन्ने ब्राह्मणे कविहस्तिनि सुनिचैव स्वपाके च पंडिता समदर्शिनः। युक्ताहारविहारस्य युक्तचेष्टस्य कर्मसु युक्तस्वप्नावबोधस्य योगो भवति दुःखः। दैवी एषा गुणमयी मम माया दुरत्यया मामेव ये प्रपद्यन्ते मायामेतां तरन्ति ते। शुक्लकृष्णे गतिहेते जगतः शाश्वते मते एकया याज्ञनावृत्तिम् अन्यया वर्तते पुनः। अनन्या चिन्तयन्तो मां ये जनाः पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम्। पत्रं पुष्पं फलतोऽयं यो मे भक्त्या प्रयच्छति तदहं भक्तिपरतम् अस्मामि प्रयतात्मनः। मन्मना भव मद्भक्तः मद्याजी मां नमस्कुरु मामे वैशसि युक्तैवम् आत्मानं मत्परायणः। एतां विभूतिं योगं च मम यो वेदि तत्त्वतः सोऽविकम्पेन योगेन युज्यते नात्र संशयः। किरीटिनं कलिनं चक्रहस्तम् इच्छामि त्वां द्रष्टुमहं तदैव तेनैव रूपेण चतुर्भुजेन सहस्रबाहो भव विश्वमूर्ते। अनपेक्षस्तु चित्तक्षः उदासीनो गतव्यतः सर्वारम्भ परित्यागी यो मद्भक्तः स मे प्रियः। अनादित्वात् निर्गुणत्वात् परमात्मायमव्ययः। शरीरस्थोऽपि कौन्तेय न करोति न लिप्यते गुणानेतानतिक्यति देहि देहः समुद्भवान् जन्म मृत्यु जरा दुःखैः विमुक्तो मृतमश्नुते। ऊर्ध्वमूलमधः साकम् अश्वत्थं प्राहुरव्ययम् छन्दांसि यस्य पर्णानि यस्तां वेद स वेदवित्। वैश्वानरो भूत्वा प्राणिनां देहमाश्रितः प्राणापानसमायुक्तः पचाम्यन्नं चतुर्विधम्। वेदे विमुक्तः कौन्तेय तमोद्वारैस्त्रिभिर्नरः आचरत्यात्मनः श्रेयः ततो याति परां गतिम्। देवद्विजा कुरुप्राज्ञा पूजनं शौचमाजवम् ब्रह्मचर्य अहिंसा च शारीरं तप उच्यते। ब्रह्मभूत प्रसन्नात्मा न शोचति न काङ्क्षति समः सर्वेषु भूतेषु मद्भक्तिं लभते पराम्। सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज अहं त्वा सर्वपापेभ्यः मोचयिष्यामि मा शुचः। यत्र योगेश्वरः कृष्णः यत्र पार्थो नरोत्तरः तत्र श्रीविजयो भूतिः ध्रुवानीतिर्मतिर्मम। ओम पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ओम शांति शांति शांति। हरि ओम श्री गुरुभ्यो नमः।